श्रीकुमारी स्तोत्रम। जगत्पूज्ये जगद्वन्दे सर्वशक्तिस्वरूपिणी पूजा गृहान कौमारी जगन्मातर्नमोऽस्तुते। त्रिपुरां त्रिगुणाधारां निर्वर्गज्ञानरूपिणीं त्रैलोक्यवन्दितां देवीं त्रिमूर्तिं पूजयाम्यहं। कालात्मिकां कलातीतां कारुण्यहृदयां शिवां कल्याणजननीं देवीं कल्याणे पूजयाम्यहम्। अनिमादिगुणाधराम् अकामकाराद्यक्षरात्मिकाम् अनन्तशक्तिकां लक्ष्मीं रोहिणीं पूजयाम्यहं। कामचारीं शुभां कान्तां कालचक्रस्वरूपिणीं कामदां करुणोदारां कालिकां पूजयाम्यहं। चण्डवीरां चण्डमायां चण्डमुण्डप्रभञ्जिनीं पूजयामि सदा देवीं चण्डिकां चण्डविक्रमां सदानन्दकरीं शान्तां सर्वदेव नमस्कृतां सर्वभूतात्मिकां लक्ष्मीं शाम्भवीं पूजयाम्यहं। दुर्गमे दुस्तरे कार्ये भवदुःखविनाशिनीं पूजयामि सदा भक्त्या दुर्गां दुर्गातिर्नाशिनीं। सुन्दरीं स्वर्णवर्णाभां सुखसौभाग्यदायिनीं सुभद्रजननीं देवीं सुभद्रां पूजयाम्यहम्। इति श्रीकुमारी स्तोत्रम्।